प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमात्मिकम् कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला प्रफुल्ल सरसीरुहनारिकेल पूगद्रुमादिसमनोहरपालिकानाम् आवादिमन्दमनिलः सह दिव्यगन्धैः लक्ष्मी सविभ्रमालोक शुभ्रो विभ्रमदक्षुषे दक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिसंवाङ्गमङ्गलाभरणाङ्गये मङ्गलानां निवासाय वेङ्कटेशाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदा सर्ववेदसाम् सदा सम्मोहनाय अस्तु वेङ्कटेशाय मङ्गलम् विद्याय सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् सदा सर्वविने सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्ते ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परदत्ताय वेङ्कटेशाय मङ्गलम् तत्सत्यं वोऽहं तत्सर्वं वोऽहं तत्पुरोर्नमः अन्तश्च मंत्राविस्तदर्शने स्वाहा आगेन्द्रसानसकुण्डलिकुं सदित्वाणकं सदासमं वरजिष्ठमोदके वरस्वाहा प्रसस्तागमन्द्रं मन्ये वदरं मातरं जस्वाहा इन्द्रावृत्तमर्जनावदेन्द्रव्य समुद्रविष्कः इन्द्रं मन्ये वदरं मातरं जस्वाहा इन्द्रो भवो ब्रह्मणोकं भीरमा भूतपरिदृष्टिः इन्द्रो भविष्यद्भुतो स्वाहा नमस्ते गणदेकाय तस्मै विशुद्धवन्दनात् यमनयत्वकं सवितादेव वर्तमानिनी के अभिराजलीयाय स्वाहा प्रसवप्रथमो देवतानां सोऽस्य प्रजान् कुशवन् पाहि अतो देवेभ्यः पशुभृग्यो वै वसवस्वस्ति स्वाहा स्वाहाभूतश्वासादिवो भेत्तुमयोगितु दाता देव्या इजामहे मार्जान् तत्प्रवाहिन्युदेत स्वाहा देवी प्रवाहिन्यनि सम्पाति भूतकुं सर्वं चन्द्रो मंत्रराज परमार्थविहीनं मामनूरुपुरवर्यवासिनं मामकादिममदाविनाशकं भजयोगानन्दपरमं गुरुं पुष्यते यस्य गात्रनिवासिनम् आत्रेयान्वयसज्जातं श्रीनिवासगुरुं यन्त्रं चरन्तम् चन्द्रोभागे शतमुखमगद्वक्षिणान्तानवानाभागश्यमास्यास्य देवदेवस्य श्रीरुक्मिणी सत्यभामासमेत श्रीवेणुगोपालस्वामिनः प्रीत्यर्थं क्रियवाणप्रयाणिकदीक्षाकृतगौणगान्निकब्रह्मं आयातभगवान् विद्योदात्तस्य జగడపు చనవుల జాజరా సగినల మంచపు జాజరా జగడపు చనవుల జాజరా సగినల మంచపు జాజరా జగడపు చనవుల జాజరా
తురుములు ముడిచిన బరువున ముల్లపు సరసపు మురిపెమున ముల్లలు తురుములు ముడిచిన బరువున ముల్లపు సరసపు మురిపెమున జల్లన పుప్పొడి జారగపతిపై చల్లేరతివలు జాజర జల్లన పుప్పొడి జారగపతిపై చల్లేరతివలు జాజర జగడపు చనవుల జాజర సగినల మంచపు జాజర జగడపు చనవుల జాజర చములపై పై గడు సింగారము నెరపెడి గంధవొడి భారపు కుచములపై పై గడు సింగారము నెరపెడి గంధవొడి చేరువ పతిపై చింతక పడతులు సారెకు చల్లేరు జాజర చేరువ పతిపై చింతక పడతులు సారెకు చల్లేరు జాజర జగడపు చనవుల జాజర సగినల మంచపు జాజర జగడపు చనవుల జాజర వాడల వాడల వెంట వాడెవో నీడ నుండి చీరలమ్మే నేత బేహారి వాడల వాడల వెంట వాడెవో నీడ నుండి చీరలమ్మే నేత బేహారి పంచభూతములనిడి పలువన్నెనూలు చంచలపు గంజితోడ చరినేసి పంచభూతములనిడి పలువన్నెనూలు చంచలపు గంజితోడ చరినేసి కొంచెపు కండెల నూలి గుణములనేసి మంచి మంచి చీరలమ్మే మారు బేహారి ఆహా భద్రం కర్ణేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్థిరైరంగైస్తుష్టువాగుంసస్తనూభిः యశేమ దేవహితం యదాయుః స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః స్వస్తి నో బృహస్పతిర్దధాతు ఓం శాంతిః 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 ఓం నమో బ్రహ్మణే నమో అస్త్వగ్నయే నమః పృథివ్యై నమ ఓషధీభ్యః నమో వాచే నమో వాచస్పతయే నమో విష్ణవే బృహతే కరోమి ఓం శాంతిః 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 ఓం నమో
वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपतयः परा दुर्माहमृषीन् मन्त्रकृतो मन्त्रपतीम् परादाम् वैश्वदेवीम् वाचमुद्यासगो शिवामदस्तान् दुष्टान् देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदम् जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापती भूतम् वदिष्ये भुवनम् वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यम् वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणम् मे प्रजायै पशूनाम् भूयादुपस्तरणमहम् प्रजायै पशूनाम् भूयासम् प्राणापानौ मृत्योर्मापातम् प्राणापानौ मामाहासिष्ठम् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीम् देवेभ्यो वाचमुद्यासगुम् शुश्रूषेण्याम् मनुष्येभ्यस्तम् मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्तिः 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 ॐ शन्नो वातः पवताम् मातरिश्वा शन्नस्तपतु सूर्यः अहानिशम् भवन्तु नः शगो रात्रिः प्रतिधीयताम् शमुषा नो व्युच्छतु समाधित्य उदेति नः शिवा नः शन्तमा भव सुमृळीका सरस्वती माते व्योमसन्दृशी इडायैवास्त्वसि वास्तु मद्वास्तु मन्तो भूयास्ममावास्तोऽस्थिस्मह्यवास्तु स भूयाद्योऽस्मान् द्वेष्टिजम् च भयन् विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठायास्थिस्मह्यप्रतिष्ठा स भूयाद्योऽस्मान् द्वेष्टिजम् च भयन् विष्मः आवातवाहि भेषजम् विवातवाहि यद्रपः त्वगुम् हि विश्वभेषजो देवानाम् दूत ईयसे द्वाभिमौ वातौ वात आसिन्धोरापरावतः दक्षम् मे अन्य आवातु पराण्यो वातु यद्रपः यददो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो धेहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भोर्मयो भूर्नो हृदे प्रण आयुगुंशितारिषतु इन्द्रस्य गृहोऽसि तन्त्वा प्रपद्ये स गुस्साश्वः सह यन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुम् प्रपद्ये नार्ताम् देवताम् प्रपद्ये श्मानमाखनम् प्रपद्ये प्रजापतेर्ब्रह्मकोशम् ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरम् बृहदग्नयः पर्वताश्च यजावातः स्वस्त्या स्वस्ति मान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानौ मृत्योर्मापातम् प्राणापानौ मामाहासिष्टम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो दधातु
मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियम् दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु द्युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः कयानश्चित्र आभुवदूती सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानाम् मगुहिष्ठो मत्सदन्धसः दृढाचिदारुजेवसु अभीषु नः सखीनामविता चरित्रूणाम् शतम् भवास्यूतिभिः वयस्सु पर्णा उपसेदुरिन्द्रम् प्रियमेधा अर्षयो नाधमानाः अपध्वान्तमूर्नुहि पूर्धिचक्षुर्मुमुग्ध्यस्मान्निधयेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतये शम्योरभिस्रवन्तु नः ईशानावार्याणाम् क्षयन्तीश्चर्षणीनाम् अपोयाचामि भेषजम् सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान्वेष्टियम् च वयम् विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मारङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा च नः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगो शमयतु अन्तरिक्षगो शान्तम् तद्वायुना शान्तम् तन्मे शान्तगो शुचगो शमयतु यौः शान्ता सादित्येन शान्ता सा मे शान्ता शुचगो शमयतु पृथिवी शान्तिरन्तरिक्षगो शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिः आदित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्गौः शान्तिरजाः शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्मः शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः तयाः गो शान्त्या नंद नंदन गोविंद नंदगोपाल नारायण गोविंद नंद किशोर മഞ്ഞപ്പെട്ട് ഞൊറിഞ്ഞുടുത്ത് കാട്ടിലഞ്ഞി മാലയിട്ട് നല്ല മുളം തണ്ടുമുളും ഗാനമോടെ ഓടിവായ് വേണുഗാനമോടെ ഓടിവായ് വേണുഗാനമോടെ ഓടിവായോ നീലാഞ്ജന സുന്ദര നീലശ്യാമ മോഹന മായ മുരളീധര മാധവ ഓ ഉണ്ണിക്കണ്ണ നിന്നെ കാണാൻ കാർമുകിലിൻ ചേലഴക് പീലിയുണ്ട് മാലയുണ്ട് പുഞ്ചിരിയോ നൂറഴക് നറു പുഞ്ചിരിയോ നൂറഴക് നറു പുഞ്ചിരിയോ നൂറഴക് ഗോകുല ജനരഞ്ജന ഗോപി വല്ലഭ മായ മുരളീധര മാധവ ഓ പീലികെട്ടി കാട്ടിലെല്ലാം മേഞ്ഞിടുന്നോരുണ്ണിയല്ലേ കണ്ണനല്ലേ കള്ളനല്ലേ മായ കാട്ടും മാരനല്ലേ വിശ്വമായ കാട്ടും മാരനല്ലേ വിശ്വമായ കാട്ടും മാരനല്ലേ കാളിയ നർത്തന ഗോവിന്ദ കൺമശഹീന കാരൊളി വർണ്ണ ഗോവിന്ദ കാരുണ്യരൂപ നീലമുകിൽ ഭംഗിയോടെ നീ അണയും നാളതിന ഗോപദനം കാത്തിരിപ്പൂ ഗോപബാല ഓടിവായോ എന്റെ ഗോപബാല ഓടിവായോ എന്റെ ഗോപബാല ഓടിവായോ
सुषुम्नः सूर्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो वेकुलयो नाम स इदं ब्रह्मक्षत्रं पातु ता इदं ब्रह्मक्षत्रं पातु ता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा ताभ्य स्वाहा प्रजापतये स्वाहा भुक्तग् स्वाहा भुक्तग् स्वाहा कर्मभिगार्या औषधि वनस्पति स्वाहा जीर्णग् स्वाहा औषधि वनस्पति गन्धर्वाप्सरसस्तेव जीर्णग् स्वाहा गोपी तीसको स्वाहा तत्पात्राधादावमाधाय पुरतो निधाय अग्निस्तृप्यतु वेदिस्तृप्यतु द्यौस्तृप्यतु पृथिवी तृप्यतु ब्रह्माद्यास्तृप्यन्ताम् ओषधि वनस्पति गन्धर्वाप्सरसश्चैव तृप्यन्ता मे दक्षिणतः पितरः पितामहा प्रपितामहा चाक्षय अनल्पनं वै तु जोगपामपौमनर्भवचनजास्यै व्यञ्जनं पुनर्देवेभ्यो हव्यं वः भूतिस्माते लभते नित्यगुं सर्वयज्ञकृतं भवेत् अग्निमारुतयोर्भूतिः आदित्यः सोमो नमः त्रयायुषं यमदग्ने कस्य वस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु मैसूर्यो प्राजो ददातु गोञ्चमे सरष्टमे जग्नोपचते नमस्त्योनं तस्मै तोपयत्ते तिरिक्तं तस्मै ते नमः बालकृतं वा चरितं वा सत्यहीनं वा पुष्पहीनं वा होतृहीनं वा स्वस्ति श्रद्धां मेधां यशः प्रज्ञां नमस्ते दक्षिणाग्नये नमः आहवनीयाय महावेद्यै नमो नमः काण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गरूपाय यज्ञेशाय नमो नमः यज्ञेशाच्युत गोविन्द माधवानन्तकेशव कृष्ण विष्णु वृषीकेश वासुदेव नमोऽस्तु ते प्रमादात् कुर्वतात्मना वा प्रकृते स्वभावात् करोमि यद्यस्य सकलं परस्मै नारायणादेति समर्पयामि अर्पणमस्तु చెప్పండి స్వామి అనేన అయ్యా మీరు అనేన అన్యోన్య సహాయాచరితేన ఏతత్ క్రియమాణ చెప్పండి అనేన అన్యోన్య సహాయ సహకారేణ మయా చరితేన క్రియమాణ బ్రహ్మోత్సవ యజ్ఞఫలం సర్వం కృష్ణార్పణమస్తు. ఆ నీళ్లు వరకు ఎంతవరకు ఉంటే ఆ నీళ్లు వదిలేసి ఇక్కడ నమస్కారం చేసుకున్నాను. దేవ తత్ర గచ్చ హుతాసన భూరజాయమానః సక్షజయేహి భువరజాయమానః సక్షజయేహి సువరజాయమానః సక్షజయేహి భూర్భువస్వరజాయమానః సక్షజయేహి మాసకం సురజామసి. లక్ష్మీరమణ గోవింద మహారాజు ముందర వైరు పడతాం. ఎవరు అది
अष्टयुग्म शस्त्रयुक्त हस्तवज्र